नक्षत्र ये दोष निवारणार्थं नक्षत्र होममहं करिष्ये। आदौ श्री मृत्यु अपमृत्यु भय निवृत्त्यर्थं స్వామి గారి అనుగ్రహంతో పోయిన సంవత్సరమే మనం కార్యక్రమం మొదలుపెట్టింది హోమాలు. అయితే పోయిన సంవత్సరము లక్ష్మీ గణపతి హోమము రుద్ర హోమం మాత్రమే చేయించగలిగాం. అక్కడ ఎవరికి కార్యక్రమం చేయించడమే బాగా ఇదనిపించింది. కానీ ఈ సంవత్సరము ఏదైనా శివాయ శ్రీమన్మహాదేవాయ నమః. నమో హిరణ్యవావేశే నాన్య దిశాంజపతయే నమో నమః వృక్షేభ్యో हरिकेशेभ्यः पशूनां नमो नमः सुस्पञ्जराय तुषीमदेवर्थीनां नमो नमः बभ्रजाय व्याधिनेन्नानां नमो नमः हरिकेशायोपवीतिने अष्टानां नमो नमः भवते हेत्ये जगदां नमो नमः रुद्राय तदाविने क्षेत्राणां नमो नमः सूदायान्त्याय यवनानां नमो नमः रोहिताय स्थपते वृक्षाणां नमो नमः मन्त्रिणे वाणिजाय कक्षाणां नमो नमः भवन्तये वारिवस्कृताय वषधीनां नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां नमो नमः कृत्स्नवीताय धावतेस्त्वनां नमः नमः सहमानाय व्याधिनीनां नमो नमः ककुभाय निशिङ्गिने स्तेनानां नमो नमः निशिङ्गिनेषु धीमते तस्कराणां नमो नमः वञ्चते परिवञ्चते स्थायूनां नमो नमः चिर्वै परिचरायारण्यानां नमो नमः सृगाभ्यो दिघागमसद्भ्यो स्नदां नमो नमः सिमद्भ्यो नक्तञ्जलभ्यः प्रकृन्तानां नमो नमः उष्णीष्णेगिरिचराय कुलुञ्चानां नमो नमः ईशमद्भ्यो धन्वाभ्यश्च नमो नमः आतन्मानेभ्यः प्रतिदधानेभ्यश्च नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च नमो नमः अस्यद्भ्यो विद्युद्भ्यश्च नमो नमः आसीनेभ्यश्च यानेभ्यश्च नमो नमः स्वमद्भ्यो जाग्रद्भ्यश्च नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च नमो नमः सभाभ्यः सभापतिभ्यश्च नमो नमः श्वेभ्यः श्वेपतिभ्यश्च नमः नमः व्याधिनीभ्यो विविध्यन्तेभ्यश्च नमो नमः औकनाभ्यस्तु हतेभ्यश्च नमो नमः गृत्सेभ्यो गृत्सपतिभ्यश्च नमो नमः प्रातेभ्यो प्रातपतिभ्यश्च नमो नमः गणेभ्यो गणपतिभ्यश्च नमो नमः रूपेभ्यो विश्वरूपेभ्यश्च नमो नमः महद्भ्यः क्षुल्लकेभ्यश्च नमो नमः अर्थिभ्यो अर्थेभ्यश्च नमो नमः अर्थेभ्यो अर्थपतिभ्यश्च नमो नमः सेनाभ्यश्च नमो नमः क्षत्रुभ्यः संग्रहीतेभ्यश्च नमो नमः सक्षभ्यो अर्थकारेभ्यश्च नमो नमः कुलालेभ्यः कर्मारेभ्यश्च नमो नमः पुण्यष्टेभ्यो निषादेभ्यश्च नमो नमः जगद्भ्यो धन्मगद्भ्यश्च नमो नमः मृगेभ्यश्च नमो नमः श्वाभ्यश्वपतिभ्यश्च नमः नेचुषधिमते च नमः तीक्ष्णेशवे च इन्द्रने च नमः स्वायुधाय च सुधन्वने च नमः स्तुत्याय च पथ्याय च नमः कार्त्याय च नीत्याय च नमः सूर्याय च धृत्याय च नमः नाट्याय च विशुद्धाय च नमः पूज्याय च अमृत्याय च नमः वर्ष्याय च नमः मेघ्याय च विद्युत्याय च नमः इंद्रियाय च दत्याय च नमः वात्याय च रेशम्याय च नमः वास्तव्याय च वास्तवाय च हर ओम हर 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 नमः सोमाय च रुद्राय च नमः सान्द्राय च अरुणाय च नमः शृंगाय च पशुपतये च नमः उग्राय च भीमाय च नमः अग्रे वधाय च दूरे वधाय च नमः अन्ते च हनीसे च नमः वृक्षेभ्यो हरिकेशेभ्यो नमः ताराय नमः शंभवे च विभवे च नमः शंकराय च नमस्काराय च नमः शिवाय च शिवतराय च नमः तीर्थाय च पूज्याय च नमः पार्याय च वाद्याय च नमः प्रतरणाय च उत्तरणाय च नमः दाद्याय च लाद्याय च नमः शिष्टाय च भेन्याय च नमस्ते गत्याय च प्रवाक्याय च नमः संगधे दिग्राम्नोकारं विष्णोर्स्वस्य वाचिनः सरभिनो मुखाकरत्प्रण आयुगुं शितार्षतु हृद्यो जातं प्रपद्यामि हृद्यो जाताय नमो नमः भवे भवेनादि भवे भवत्मां भवोद्धवाय नमः श्री बालब्रह्मेश्वर स्वामी देवताभ्यो नमः चक्रेण घोरेभ्यो घोरेभ्यो घोर घोरत्रेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः शुद्धाचमनीयं समर्पयामि। ओम जय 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 गंगादेव स्वाहा ओम जय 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 गंगादेव स्वाहा ओम जय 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 गंगादेव स्वाहा स्वाहा
ओम श्री ह्रीं क्लीं ग्लौं गणपतये नमः शमाने स्वाहा स्वाहा ओम श्री ह्रीं क्लीं ग्लौं गणपतये नमः शमाने स्वाहा स्वाहा ओम श्री ह्रीं क्लीं ग्लौं गणपतये नमः शमाने स्वाहा स्वाहा ओम श्री ह्रीं क्लीं ग्लौं गणपतये नमः शमाने स्वाहा स्वाहा ओम श्री ह्रीं क्लीं ग्लौं गणपतये नमः शमाने स्वाहा स्वाहा ओम श्री ह्रीं क्लीं ग्लौं गणपतये नमः शमाने स्वाहा स्वाहा ओम श्री ह्रीं क्लीं ग्लौं गणपतये नमः शमाने स्वाहा स्वाहा ओम श्री ह्रीं क्लीं ग्लौं गणपतये नमः शमाने स्वाहा स्वाहा ओम श्री ह्रीं क्लीं ग्लौं गणपतये नमः शमाने स्वाहा स्वाहा ओम श्री ह्रीं क्लीं ग्लौं गणपतये नमः शमाने स्वाहा स्वाहा ओम श्री ह्रीं क्लीं ग्लौं गणपतये नमः शमाने स्वाहा स्वाहा చెప్పండి బుర్ర అరిష్టేదో సంప్రాప్తే బుర్ర హవనాంజ కాలయే బుర్ర జ్ఞానం ప్రత్యక్షామి మమ బుద్ధి తీరోగ శాంతయే బుధాయ बुधाय అరిష్టేదో సంప్రాప్తే చేతు హవనాంజ కాలయే ఏదు జ్ఞానం ప్రపక్ష్యామి మమ జ్ఞాన తీరోగ శాంతయే ఏతమేమః ఏతం బ్రహ్మణ్యేవ వేదేవం తం తేజోత్వాత్మనేతి గుణయోగయామి తం అమృతాత్మనే అమృతయే యత్వాత్మయామి संसर्वत्मने आदित्यादि नवग्रहाय नमो राज्याय च रेश्म्याय च स्वाहा ओम नमः सोमाय च रुद्राय च स्वाहा नमः शंगाय च पशुपतये च स्वाहा नमो अग्रे वधाय च दूरे वधाय च स्वाहा नमो वृक्षेभ्यो हरिकेशेभ्यः स्वाहा नमः शंभवे च मयोभवे च स्वाहा नमः शिवाय च शिवतराय च स्वाहा नमः पार्याय च वार्याय च स्वाहा नमः आतार्याय च लाद्याय च स्वाहा नमः सिगत्याय च प्रवाख्याय च स्वाहा नमः किकौशिलाय च क्षयनाय च स्वाहा नमो घोष्ट्याय च गृह्याय च स्वाहा नमः काट्याय च गह्वरेष्ठाय च स्वाहा नमः पागोसर्याय च रस्याय च स्वाहा नमो लोप्याय च लप्याय च स्वाहा नमः पर्ण्याय च पर्णसिद्ध्याय च स्वाहा नमः
किदते च प्रकिदते च स्वाहा नमो वचन्मख्येभ्यो देवानागो हृदयेभ्य स्वाहा नमामि वक्येभ्यो देवानागो महेन्द्रस्य मे दावित्रस्य मे दारस्वतस्य मे पौष्टस्य मे पार्थिवस्य मे हारियो जनस्य मे आद्यस्य मे इन्द्रेभ्यस्य मे रहितस्य मे वेलस्य मे दृष्ट्यास्य मे योगस्य मे चौदास्य मे ग्रामास्य मे स्वरोत्पलोत्सभास्य मे जमनस्य मे द्वारकलस्य मे ऊतमुच्यमानमनीयस्य मार्गे अर्धस्य मे वृद्धानस्य मे गृहास्य मे रथस्य मे पुरोडाशास्य मे पचत् वृद्धस्य मे स्वयाकारस्य मे स्वाहा आद्यस्य मे गर्भस्य मे रथस्य मे सूर्यस्य मे प्राणस्य मे स्वमेधस्य मे पृथ्वीस्य मे दित्यस्य मे दित्यस्य मे द्योस्य मे चत्वरे रङ्गुले यदेस्य मे जगद्धारकल्पनात्रयोर्विष्याप्रातन्तरे च मे जगद्धारकल्पितागु स्वाहा वसाच मे त्रिगुच्च मे त्रिगुवेच मे नित्यवाच मे नित्येच मे पंचाविच मे पंचाविच मे त्रिवत्सच मे त्रिवत्साच मे त्रिगवाच मे त्रिगवच मे मस्तवाच मे मस्त इक्षाच मे वसाच मे गवच मे रेहच मे अद्वांच मे जैनच माच जगद्धारकल्पता प्राणो जगद्धारकल्पता पानो जगद्धारकल्पता चक्षुर जगद्धारकल्पता अनुश्रोत जगद्धारकल्पता अम्मनो जगद्धारकल्पता अम्बा जगद्धारकल्पता माता जगद्धारकल्पता जगद्धार जगद्धारकल्पितागु स्वाहा एकाच मे दशच मे पंचच मे सप्तच मे नवच मे एकादश मे त्रयोदश मे पंचदश मे सप्तदश मे नवदश मे एकविंशोदश त्रयोदश मे पंचविंशोदश मे सप्तविंशोदश मे नवविंशोदश मे एकविंशोदश मे त्रयोदश मे द्वादश मे षोडश मे विंशोदश मे चतुर्विंशोदश मे अष्टाविंशोदश मे द्वादशोदश मे षट्विंशोदश मे चत्वारिंशोदश मे साडत्वारिंशोदश मे पांचदश मे पञ्चादश चतुर्दश चतुर्दश मुहूर्तादश चान्दायश चातुर्दश भुवनश्च भुवनश्चाधिपतिश्च इडा देवहोर्मणोर्यज्ञने बृहस्पतिरुक्ता मधानि चकोषि सद्विश्वे पृथिवीमा धर्मामाहि गोषेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमतीन् देवेभ्यो वाचमुद्यासको शुश्रूषेर्यां मनुष्यस्तं मा देवा वन्तु शोभायै पितरो वदन्तु स्वाहा ओम आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं सूर्यां मृण्मयीं लक्ष्मीं जातवेदो नमामः स्वाहा नमामः जातवेदो लक्ष्मीं नमगामिनीं यस्यां मरण्यं प्रभूतं गावो दास्योऽस्मान् विन्देयं पुरुषाणां स्वाहा ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा ते अग्ने समिधः सप्त जिह्वा सप्त ऋषयः सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्वा यजन्ति सप्तयो निरावरणस्वाघृतेन पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति स्वाहा वसोर्धारा अंजुहोति वसोर्मेधारा सदिति वा एषा हूयते घृतस्य वा एनमेषा धारामस्मिन् लोके बिन्वमानोपतिष्ठता आज्यनुजहोति तेजो वा आज्यन्तेजो वसोर्धारा तेजसैवास्मै तेजो वरुन्धेजो कामावे वसोर्धारा कामानेवावरुन्धेयं कामयेता प्राणानस्यान्नाद्यं वि